दक्षिणामूर्ति वर्णमाला स्तोत्रम्। दक्षिणामूर्ति चतुर्विंश त्रिवर्णमाला स्तोत्रम्। ओम मित्येतद्यस्य बुधैर्नाम गृहीतम् यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातः स्वस्वपदस्था विधिमुख्यास्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। नम्राङ्गानां भक्तिमतां यः पुरुषार्थान् दत्त्वा चिप्रं हन्ति च तत्सर्वविपत्तिः। पादाम्बोजादस्तनिपातस्मृतिमीशं तं प्रत्यन्दं दक्षिणवक्त्रं कलयामि। मोहद्वस्यै वैणिकवैयासिकी मुख्याः संविन्मुद्रा पुस्तकवीनाक्षगुणान्यं हस्ताम्बोजैर्बिभ्रतमारातितवन्तस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। भद्रारूढं भद्रदमारादयितॄणां भक्तिश्रद्धापूर्वकमीशं प्रणमन्ति आदित्यायं वाञ्छितसिद्ध्यै करुणाब्धिं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। गर्भान्तःस्थाः प्राणिन एते भवपाशच्छेदे दक्षं निश्चिन्तवन्तः शरणं यम्। आराढ्याग्रि प्रस्फुरदम्भोरुहयुग्मं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। वक्त्रं धन्याः संस्मृति वाद्येरतिमात्राद् भीताः सन्तः पूर्णशशाङ्कद्युतीयस्य सेवेन्ते ध्यासीन मनन्तं वटमूलं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। तेजः स्तोमैरङ्गदसङ्घाटितभास्वन् माणिक्योर्थैर्भासितवृक्षोरुचिरैर्यः तेजोमूर्तिं कानिलतेज प्रमुखाद्बिम्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। दद्याद्यादिद्रव्यक कर्माण्यखिलानि त्यक्त्वा काङ्क्षा कर्मफलेष्वत्र करोति यज्जिज्ञासां रूपफलार्थी चितिदेवस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। चिप्रं लोकेयं भजमानः पृथुपुण्यः प्रध्वस्ताभिः प्रोज्जितसंसृत्यखिलार्थिः प्रत्यग्भूतं ब्रह्मपरं सन्नमते यस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। नानेत्येवं यन्मुनमत्यस्थितवर्णान् भक्ता काले वर्णगृहीते प्रजपन्तः मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रास्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। मूर्तिश्चानिर्जितमन्दाकिनिकुन्द प्रालेयाम्भोराशिद्वा भूतिसुरेभा यस्याभ्राभा हासाविदो दक्षशिरोदिस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्वीची वल्लिविराजत्सुरसिन्धुं नित्यं सूक्ष्मं नित्यनिरस्ताखिल दोषं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। येन ज्ञातेनैव समस्तं विदितं स्याद्य स्मादन्यद्वस्तु जगत्यां शशशृङ्गं यं प्राप्तानां नास्ति परं प्राप्यमानिदं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। मत्तो मारो यस्य ललाटाक्षि भवाग्नि स्फूर्जत्कीलप्रोषितभस्मीकृतदेहः तद्भस्मासीद्यस्य सुजातः पटवासस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। ह्याम्भोराशो संसृतिरूपे लुटतां तत्पारं गन्तुं यत्पदभक्तिदृढनौका सर्वाराध्यं सर्वगमानन्दपयोनिधिं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। मेधाव्यास्यादिन्दुवतंसं धृतवीनं कर्पूराभं पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन्यस्य वपुर्द्राट्निमिषार्थं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। धाम्नां धाम प्रौढरुचीनां परं यत्सूर्यादीनां यस्य स हेतुर्जगदादेः एतावान्यो यस्य न सर्वेश्वरमीड्यं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि। प्रत्याहारप्राणनिरोधादिसमर्थैर्भक्तैर्दान्तैः सम्य
तचितैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरया यस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि ज्ञांसी भूता प्राणिन एतान् फलदाता चित्तान्तस्त प्रेरयति स्वे सकलेऽपि कृत्ये देवः प्राक्तन कर्मानुसरः समस्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि प्रज्ञामात्रं प्रापितसंविनिजभक्तं प्राणाच्छादे प्रेरयितारं प्रणवार्थं प्राहुः प्राज्ञा विदितानुश्रवतत्वास्तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि यस्यां ज्ञानादेव नृणां संश्रुतिबोधो यस्य ज्ञानादेव विमोचो भवतीति स्पष्टं ब्रूते वेदशिरो देशिकमाद्यं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि चन्ने विद्यारूपपटेनैव च विश्वं यत्राद्यस्त्वं जीवपरेशत्वमपीदं भानुर्भानुष् वं भुवदस्ता किल भेदं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि स्वापस्वप्नौ जाग्रदवस्थापि न यत्र प्राणश्वेतः सर्वगतो यः सकलात्मा कूटस्थो यः केवलसच्चित्सुखरूपस्थं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि हा हेत्येवं विस्मयमेयुर्मुनिमुख्या ज्ञाते यस्मिन् स्वात्मतः यानात्मविमोह प्रत्यग्भूते ब्रह्मणि यत् यातः कथमित्तं तं प्रत्यञ्जं दक्षिणवक्त्रं कलयामि ऐषा रम्यैर्मत्तमयूराभिदवृते राधौ क्लुप्ता यन्मनुवर्णैर्मुनिभङ्गी तामेवैतां दक्षिणवक्त्रं कृपया सा ऊरीकुर्यादेशिकसम्राट् परमात्मा इति श्रीमत्परमहंसपरिव्रजाकाचार्यस्य श्रीगोविंद भगवत्पूजपादशिष्यस्य श्रीमच्चंकर भगवतः कृतौ श्रीदक्षिणमूर्ति वर्णमाला स्तोत्रं संपूर्णम्।